अस्तु धन्वने बाहुभ्यामुत ते नमः। या तहिषु शिवतमा शिवं बभूव ते धनुः। शिवा शरभ्यायादवतया नो रुद्रमिडया। या ते रुद्र शिवा तनूरघोरा पापनाशिनी। तया नस्तनुभाषन्तमया गिरिशन्ताभिजातशीः। यामिषुं गिरिशन्तहस्ते बिभर्षस्तवे। शिवां गिरित्ततां कुरु माहि पुंसीः पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्चावदामसि। यथा नः सर्वमिज्जगत यक्ष्मगुं सुमना असत्। अद्य वोचदधिभक्ता प्रथमो दैव्यो द्विषक्। अहीतुश्च सर्वा जम्भयत् सर्वा आक्षयातु धान्यः। असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः। ये चेमागुं रुद्रा अभितो दिक्षुश्चिता सहस्रशो वैशागुं एड ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः। उदैनं गोपा अदृशन्नदृशन्नुदहार्यः। उदैनौ विश्वा भूतानि स दृष्टो मृडयाति नः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे। अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्तियोर्जाम्। याश्च ते हस्त इषवः पराता भगवो वपा। अवदद्यदनुस्त्वगुं सहस्राक्षशते शुधे। निशील्य शल्यानां मुखा शिवो नः सुमना भव। विद्यन्ननुक्कपर्दिनो विशल्यो बाणवागुम्भुता। अनेशन्नस्येषव आहुरस्य निशङ्गतिः। या ते हेतिर्मीदुष्टमहस्ते बभूव ते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधाय नागताय कृष्णवे। उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने। परिते धन्वनो हेतिरस्मान् कृणक्तु विश्वतः। अधो यमिषुतिस्तवारे अस्मन्निधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये। नमो नमः सस्पिञ्जराय कृषिमते पथीनां पतये। नमो नमो बभ्लुषाय विद्याधिने नानां पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये। नमो नमो भवस्य हेत्यै जगतां पतये। नमो नमो रुद्राय तथाविने क्षेत्राणां पतये। नमो नमः सूताय हन्त्याय वनानां पतये। नमो नमो रोहिताय स्तपतये वृक्षाणां पतये। नमो नमो मन्त्रिणे वाणिजाय
दक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण विशुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्विताविद्यो जिगागुं सद्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चरद्भ्यः प्रदन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुरुञ्जानां पतये नमो नमः भिक्षुमद्भ्यो धन्वाभिभ्यश्च वो नमो नमः आधन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजतभ्यश्च वो नमो नमः समाभ्यः समापतिभ्यश्च वो नमो नमो अश्वेभ्यो श्वपतिभ्यश्च वो नमः व्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नमः उगणाभ्यस्त्रगुं हविभ्यश्च वो नमो नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो नखपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमः तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यः श्वनिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिखिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च क्षितिभिष्टाय च नमो मेघस्तमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृत्वने च नमो अग्र्याय च प्रथमाय च नमः आशते चाजिलाय च नमः शीघ्रियाय च शीघ्राय च नमः ऊर्ण्याय चावस्वन्याय च नमः स्रोतस्याय च दीर्घ्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च परल्पाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च परिसर्गाय च नमो ज्ञान्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः स्वोक्याय च वसान्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः
आशुषेणाय चाशुरताय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरूतिने